ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि
अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्लौं टः डः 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 हुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्ते अन्धिनि नमः रुन्धे रुन्तिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः
सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टहडहडहडहुम् अस्त्राय पठ ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवति वार्तालि वार्तालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः झम्बे झम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगदिजिह्वास्तम्भनं कुरु कुरु शीघ्रं वश्यम् ऐं ह्यौं टहडहडहडहुम् अस्त्राय पठ